नित्यं वनात्सु मनसः फलमूलसमित्कुशान् पत्राङ्कुरमृतो पश्चा काले काल उपाहरत् एवं तस्या व्रतस्थाय व्रतछिद्रं हतिर्निप रेप्सुः पद्यचरज्जिह्यो मृगहेव मृगाकृतिः नाद्यगच्छद्रतच्छिद्रं ततपरोऽथ महीपते चिन्तां तीव्रां गतशक्रः केन मेषाच्छिवं त्विह एकदा साधु संध्याया मुच्छिष्टा व्रतकर्षिता अस्पृष्टवार्यधोताङ्घ्रे शुष्वापविधिमोहिता लब्ध्वा तदनन्तरं शक्रो निद्राप्रहितचेतसः दिते प्रविष्ट उदरं योगेशो योगमायया चकर्त सत्तधा गर्भं वज्रेण कनकप्रभं रुदन्तं सप्तधैकैकं मारोदिरिति तान् पुनः ते तमूचुहुत्पाट्यमानः सर्वे प्रञ्जलयो नृप नो जिगांससि किमिन्द्र भ्रातरो मरुतस्तव मा भैष्ट भ्रातरो मह्यं यूयमित्याह कौशिकः अनन्यभावान् पार्षदान् नात्मनो मरुतां गणान् न ममारदितेर्गर्भ श्रीनिवासानुकम्पया बहुधा कुलिशक्षुण्णो द्रोण्यस्त्रेण यथा भवान् सकृदिष्टादिपुरुषं पुरुषो याति साम्यतां संवत्सरं किञ्चिदूनं दित्यायद्धरिरर्चितः सजोरिन्द्रेण पञ्चाशत् देवास्ते मरुतो भवन् व्यपोह्य मातृदोषं ते हरिणा सोमपाकृताः दितिरुत्थाय ददृशे कुमारानलप्रभान् इन्द्रेण सहितान् देवे पद्यतुष्यदनिन्दिता अथेन्द्रमाहतातहमादित्यान् भयावहम् अपत्यमिच्छत्यनचरं व्रतमेतसुदस्फुरम् एकः सङ्कल्पितः पुत्रः सप्तसप्ताभवन् कथं यदि ते विदितं पुत्र सत्यं कथय मामृषा इन्द्र उवाच अम्बतेऽहं व्यसतिम् उपधार्यागतोऽन्तिकं लब्धान्तरोच्छिदं गर्भम् अर्थबुद्धिर्न धर्मवे कृतो मे सप्तधा गर्भ आसन् सप्तकुमारकाः तेऽपि चैकैकसो वृक्णाः सप्तधानापि मम्रिरे ततस्तत्परमाश्चार्यं वीक्षाध्यवसितं मया महापुरुषपूजायाः सिद्धेकाप्यनुसङ्गिणी आराधनं भगवत इह मानानिराशिषः ये तु नेच्छन्त्यपि परं तेष्वार्थकुशला स्मृताः आराध्यात्मप्रदं देवं स्वात्मानं जगदीश्वरं को वृणीते गुणस्पर्शं बुधश्चान्नरकेऽपि यत् तदिदं मम दौर्जन्यं बालिशस्य महीयसे क्षन्तमर्हसि मातस्त्वं दिष्टया गर्भो मृथोत्थितः श्रीशुक उवाच इन्द्रस्तयाभ्यनुज्ञातः शुद्धभावेन तुष्टया मरुद्भिः सह तां नत्वा जगामत्रिदिवं प्रभुः एवं ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसे मङ्गलं मरुतां जन्म किं भूयः कथयामि ते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे मरुदुत्पत्ति कथनं नामाष्टादशोऽध्यायः ॐ श्रीपरमात्मने नमः श्रीमद्भागवतम् सप्तमः स्कन्धः अथ प्रथमोऽध्यायः राजोवाच समः प्रियः सुहृद् ब्रह्मान् भूतानां भगवान् स्वयम् इन्द्रस्यार्थे कथं दैत्यान् वधे द्विषमो यथा न ह्यस्यार्थ सुरगणेः साक्षान्निःश्रेयसात्मनः नैवासुरेभ्यो विद्वेषो नाद्वेगश्चागुणस्य हि इति नः सुमहाभाग नारायणगुणान् प्रते संशयः सुमहाञ्जातस्तदभवांश्चेतुमर्हते श्रीशुक उवाच साधु पृष्टं महाराज हरे चरितमद्भुतं यद्भागवत्महात्म्यं भगवद्भक्तिवर्धनं गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः नत्वा कृष्णाय मुनये कथयिष्ये हरेः कथां
निर्गुणोऽपि ह्यजो व्यक्तो भगवान् प्रकृतिः परः स्वमाया गुणमाविश्य बाध्यबाधकतां गतः सत्त्वं रजस्तम इति प्रकृतेर्नात्मनो गुणा न तेषां युगपद्राजन् रास उल्लास एव वा जयकाले तु सत्त्वस्य देवर्षीन् रजसोऽसुरान् तमसो यक्षरक्षांसि तत्कालानुगुणो भजत् ज्योतिरादिरिवाभाति संघातान्न विविच्यते विदन्त्यामानमामस्थम् मथित्वा कवयोन्ततः यदा सृशिक्षुः पुर आत्मनः परो रजासृजत्येष पृथक् स्वमायया सत्त्वं विचित्रासुरिरंसुरीश्वरः शयिष्यमाणस्तम ईरयत्यशौ कालं चरन्तं सृजति स आश्रयं प्रधानपुंभ्यां नरदेव सत्यकृत् य एष राजन्नपि काल ईशिता सत्त्वं सुरानीकमिवेध्ययत्यतः तत्प्रत्यनीकान् सुरान् सुरप्रियो रजस्तमस्कान् प्रमिणोत्युरुष्टवाः अत्रैवोदाधितः पूर्वम् इतिहासः सुरर्षिणा प्रीत्या महाकृतो राजन् पृच्छते जातशत्रवे दृष्ट्वा महाद्भुतं राजा राजसूये महाकृतो वासुदेवे भगवते सायुज्यं चेदि भुभुजः तत्रासीनं सुरर्षं राजा पाण्डुसुतः क्रतो पप्रच्छ विस्मितमना मुनीनां शृणवतामिदं युधिष्ठिर उवाच अहो अत्यद्भुतं ह्येत दुर्लभे कान्तिनामपि वासुदेवे परे तत्त्वे प्राप्तिचेद्यस्य विद्विषः एतद्वेदितुमिच्छामः सर्व एव वयं मुने भगवन्निन्दयावेनो द्विजेस्तमसि पातितः तमघोषसुतः पाप आरभ्य कलभाषणात् सम्प्रत्यमर्षि गोविन्दे दन्तवक्त्रश्च दुर्मतिः शपतो रसकृत विष्णुं यद् ब्रह्म परमव्ययम् पित्रो न जातो जिह्वायां नान्धं विवशतुस्तमः कथं तस्मिन् भगवते दुर्वग्राहधामने पश्यतां सर्वलोकानां लयमीयतु रञ्जसा एतद्भ्राम्यति मे बुद्धिर्दीपार्चिरिव वायुना ब्रूह्येतदभुततमं भगवांस्तत्र कारणं श्रीशुक उवाच राज्ञस्तद्वच आकर्ण्य नारदो भगवान् ऋषिः तुश्चः प्राहतमाभाष्य शृणवत्यास्तत्सदः कथाः नारद उवाच निन्दनस्तव सत्कारण्यकारार्थं कलेवरं प्रधानपरयो राजन् विवेकेन कल्पितं हिंसा तदभिमानेन दण्डपारुष्यरोर्यथा वैषम्यमिह भूतानं ममाहमिति पार्थिव यन्निबद्धोऽभिमानोऽयं तद्वद्धात् प्राणिनां वदः तथा न यस्य कैवल्याद्भिमानोऽखिलात्मनः परस्य दमकर्तुर्हि हिंसाकेनास्य कल्प्यते तस्माद्वैरानुबन्धेन निर्वैरेण भयेन वा स्नेहात्कामेन वा युञ्ज्यात् कथञ्चिन्नेक्षते पृथक् यथा वैरानुबन्धेन मर्त्यस्तन्मयतामियात् न तथा भक्तियोगेन इति मे निश्चिता मतिः कीटः पेशश्कृतारुद्धः कुण्डयायां तमनुस्मरन् संरम्भभययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवते मायामनुज ईश्वरे वैरेण पूतपापाम्नास्तमापुरनुचिन्तया कामाद्वेषाद्भयात् स्नेहात् यथा भक्तेश्वरै मनः आवेश्य तदघं हित्वा बहवस्तद्गतिं गताः गोप्यः कामाद्भयात् कंस
द्वेषाचिद्यादयो नृपाः सम्बन्धाद्विष्णयः स्नेहात् यूयं भक्त्या वयं विभो कथमोऽपि न वेनः स्यात् पञ्चानां पुरुषं प्रते तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत् मातृश्वासेयो वश्चेद्यो दन्तवक्त्रश्च पाण्डव पार्षत्प्रवरो विष्णुर्विप्रसापात्पदाच्युतो युधिष्ठिर उवाच कीदृशः कस्य वा शापो हरिदासाभिमर्शनः अश्रद्धेय इवाभाति हरेरेकान्तिनाम्भवः देहेन्द्रियासुहीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बन्धम् एतदाख्यातुमर्हसि नारद उवाच एकदा ब्रह्मणः पुत्रा विष्णुर्लोकं यदृच्छया सनन्दनादयो जग्मुश्चरन्तो भुवनत्रयम् पञ्चसडायनार्भाभः पूर्वेषामपि पूर्वजाः दिग्वासत शिशून् मत्वा द्वाहस्थोतान् प्रत्यषेधताम् अशपन् कुपिता एवं युवां वासं न चार्हतः रजस्तमोभ्यां रहिते पादमूले मधुद्विषः पापिष्ठामासुरीं योनिं बालिशो यातमाश्वतः एवं शप्तो सभवनात् पतन्तो ते कृपालुभिः प्रोक्तो पुनर्जन्मभिर्वां त्रिभिर्लोकाय कल्पताम् जज्ञाते तोदितेः पुत्रौ दैत्यदानववन्दितौ हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षोऽनुजस्ततः हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षोधरुद्धारे बिभ्रता शोकरं बभुः हिरण्यकशिपुः पुत्रं प्रह्लादं केशवप्रियं जिघांसुरकरोन्नाना यातना मृत्युहेतवे सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनं भवत्तेजसा स्पृष्टं नाशक्नोद्धन्तुमुद्यमे ततस्तो राक्षसौ जातौ केशिन्यां विश्रवस्तुतौ रावणः कुम्भकर्णश्च सर्वलोकोपतापनौ तत्रापि राघवो भूत्वा न्यहनच्छापमुक्तये रामवीर्यं श्रोष्यसि त्वं मार्कण्डेयमुखात् प्रभो तावेव क्षत्रियो जातौ मातृस्वस्त्रात्मजौ तव अधुना शापनिर्मुक्तौ कृष्णचक्रहतान्वशौ वैरानुबन्धतीव्रेण ध्यानेनाच्युतसात्मतां नीतो पुनर्हरे पार्श्वं जगमतुर्विष्णुपार्षदो युधिष्ठिर उवाच विद्वेषो दयिते पुत्रे कथमासीन्महात्मने ब्रूहि मे भगवन्येन प्ररादस्याच्युतात्मता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कंधे प्रह्लाद चरितोपक्रमे प्रथमोऽध्यायः अथ द्वितीयोऽध्यायः नारद उवाच भ्रातर्येवं विनिहते हरिणा गोडमूर्तिना हिरण्यकशिपुराजन् पर्यतप्य दृशाशु च आह चेदं रुषा घूर्णः सन्दश्च दशनच्छदः कोपो जलद्भ्यां चक्षुर्भ्यां निरीक्षन् धूम्रमम्बरं करालद्रष्टोग्रदृष्ट्या दुष्प्रेक्षभ्रिकुटीमुखः शूलमुद्यम्य सदशे दानवानिदमब्रवीत् भो भो दानवदैतेया द्विमूर्धंस्त्र्यक्षसंबर शतबाहो हयग्रीव नमुचे पाक इल्वल विप्रचित्ते मम वचः पुलो मन्शकुनादयः शृणुतानन्तरं सर्वे क्रियतामाशुमाचिरम् सपत्नैर्घातित क्षुद्रैर्घाता मे दयितसृहित प्राश्निर्ग्राहेण हरिणा सुमेनाप्युपधावने तस्य त्यक्त्यस्वभावस्य
घृणेर्मायावनौकसः भजन्तं भजमानस्य बालस्येवास्थितरात्मनः मच्छूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै रुधिरप्रियं तर्पयिष्ये भ्रातरं मे गतव्यथः तस्मिन् कूटे हिते नष्टे कृत्तमूले वनस्पतौ विटपा इव शुष्यन्ते विष्णुप्राणादिवौकसः तावज्ज्ञातभुवं यूयं विप्रक्षत्रसमेधिताम् सूदयध्वं तपोयज्ञ स्वाध्यायव्रतदानिनः विष्णुर्द्विजक्रियामूलो यज्ञो धर्ममयः पुमान् देवर्षिपितृभूतानां धर्मस्य च परायणम् यत्र यत्र द्विजागावो वेदावर्णाश्रमाक्रियाः तं तं जनपदं यात सन्दीपयत वृश्चत इति ते भर्तृनिर्देश मादाय शिरसादृताः तथा प्रजानां कदनं विदधो कदनप्रियाः पुरग्रामव्रजोद्यान क्षेत्रारामाश्रमाकरान् खेटखर्वटघोषांश्च दधुः पत्तनानि च केचित् खनित्रैर्बिभुदुः सेतुप्राकारगोपुरान् आजिव्यांश्चिच्छिदुर्वृक्षान् केचित् परशुपाणयः प्रादहन् शरणानन्ये प्रजानां ज्वलितोल्मुखेः एवं विप्रकृते लोके दैत्येन्द्रानुचरेर्मुहुः दिवं देवाः परित्यज्य भुवि चेरललक्षिताः हिरण्यकशिपुर्भ्रातुः सम्परे तस्य दुःखितः कृत्वा कटोदकादीनि भ्रातृपुत्रान् सान्त्वयत् शकुनिं शम्बरं धृष्टं भूतसन्तापनं मृगं कालनाभं महानाभं हरिमश्रोमथोत्कचम् तन्मातरं वृषाभानं दितिं च जननीं गिरा शलक्षणयादेशकाल य इदमाह जनेश्वर हिरण्यकशिपुरुवाच अम्बाम्ब हे वधो पुत्रा वीरं मार्हत शोचितुं रिपोरभिमुखे श्लाघ्यः शूराणां वद ईप्सितः भूतानामिह संवासः प्रपायामि वसुव्रते देवेनेकत्र नीतानाम् उन्नीतानां स्वकर्मभिः नित्य आत्माव्ययः शुद्धः सर्वगः सर्ववित्परः धत्ते सावात्मनो लिङ्गं मायया विसृजन् गुणान् यथाम्भसा प्रचलता तरवोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते चलतीव भू एवं गुणैर्भ्राम्यमाणे मनस्य विकलः पुमान् याति तत्साम्यतां भद्रे ह्य लिङ्गो लिङ्गवानिव एष आत्मविपर्यात ह्य लिङ्गे लिङ्गभावना एष प्रिया प्रियैर्योगो वियोगः कर्म संसृतिः सम्भवश्च विनाशश्च शौकश्च विविधस्मृतः अविवेकश्च चिन्ता च विवेकास्मृतिरेव च अत्राप्युदहारन्तीं मितिहासं पुरातनं यमस्य प्रेतबन्धूनां संवादं तं निबोधत उशी नरेश्वभुद्राजा सुयज्ञ इति विश्रुतः सपत्ने निहतो युद्धे ज्ञातयस्तमुपासत विशीर्णरत्नकवचं विभ्रष्टाभरणस्रजं शरनिर्भिन्नहृदयं शयानमश्रिगाविलं प्रकीर्णकेशं भक्ष्ताक्षं रभसादष्टदच्छदं रजः कुण्ठमुखाम्भोजं छिन्नायुधभुजं मृधे उशी नरेन्द्रं विधिना तथा कृतं पतिं महिष्यः प्रसमीक्ष दुःखिताः हतास्मनाथेति करैरुरोभृशं घ्रन्त्यो मुहुस्तत्पदयोरुपापतन् रुदत्य उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्चन्त्य अस्त्रैः कुचकुङ्कुमारुणेः विस्रस्तकेशाम्भरिणा शुचन्द्रिणां सृजन्त्य आक्रन्दनया विलेपिरे
अहो विधात्रा करुणे नपः प्रभो भवान् प्रणीतो दृगगोचरां दशाम् उषी नराणामसि वृत्तिदः पुरा कृतोऽधुना येन शुचां विवर्धनः त्वया कृतज्ञेन वयं महीपते कथं विनास्याम सुहृत्तमेन ते तत्रानुयानं तव वीरपादयोः शुश्रूषतीनां दिशयत्र यास्यसि एवं विलपतीनां वै परिगृह्य मृतं पतिम् अनिच्छतीनां निर्हार मर्गोस्तं सन्न्यवर्तत तत्र प्रेतबन्धूनां आश्रित्य परिदेवितम् आहतान् बालको भूत्वा यमः स्वयमुपागतः यम उवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोह यत्रागतस्तत्र गतं मनुष्यं स्वयं सधर्मा अपि शोचन्त्यपार्थम् अहो वयं धन्यतमा यदत्र त्यक्ता पितृभ्यां न विचिन्तयाम अभक्ष्यमाणा अबलावृकादिभिः सरक्षिता रक्षति यो हि गर्भे य इच्छयेशः सृजतीदमव्ययो य एव रक्षत्यवलुम्पते च यः तस्याबलः क्रीडनमाहुरेशिषु तराचरं निग्रह संग्रहे प्रभु पथिच्युतं तिष्ठति दिष्ट रक्षितं गृहे स्थितं तद्विहतं विनश्यति जीवत्यनाथोऽपि ततीक्षितो वने गृहेऽपि गुप्तोऽस्य हतो न जीवति भूतानि तैस्तेर्निजयो निकर्म भिर्भवन्ति काले न भवन्ति सर्वशः न तत्र आत्मा प्रकृतावपि स्थितस्तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं यथा पृथक् भवति कमीयते गृहम् यथोदकः पार्थिव तेजसेर्जनः कालेन जातो विकृतो विनश्यते यथा नलो दारुषु भिन्न ईयते यथा निलो देहगतः पृथक् स्थित यथा नभ सर्वगतं न सज्जते तथा पुमान् सर्वगुणाश्रयः परः सुयज्ञोऽनन्वयं शेते मूढायमनुशोचत यः श्रोता यो नु वक्तेह स न दृश्यते कर्हि चेत् न श्रोता ननुवक्तायं मुख्योऽप्यत्र महानशो यस्त्विहेन्द्रियवात्मात्मा स चान्य प्रणदेहयो भूतेन्द्रियमनोलिङ्गान् देहानुच्चावचान् विभु भजत्युत्सृजते हन्यस्तच्चापि स्वेन तेजसा यावलिङ्गान्वितो ह्यात्मा तावत् कर्म निबन्धनम् ततो विपर्ययः क्लेशो मायायोगनुवर्तते वितथाभिनिवेशोऽयं यद्गुणेष्वर्थदृग्वचः यथा मनोरथ स्वप्नः सर्वमेन्द्रियकं दृशा अथ नित्यमनित्यं वा नेह शोचन्ति तद्विदः नान्यथा शक्यते कर्तुं स्वभावः शोचितामिति दुग्धको विपने कश्चित् पक्षिणां निर्मितोऽन्तकः वितत्य जालं विदधे तत्र तत्र प्रलोभयन् कुलङ्गमिथुनं तत्र विचरत्समदृश्यत तयोः कुलिङ्गीं सहसा लुब्धकेन प्रलोभिता सा सज्जतश्चस्तस्यां महिषिकालयन्त्रिता कुलिङ्गस्तां तथा पन्नां निरीक्ष्य भीषदुःखितः स्नेहादकल्पः कृपणः कृपणां पर्यदेवयत् अहो अकरुणो देव स्त्रीकरुणया विभुः कृपणं मनुशोचन्त्या दीनया किं करिष्यते कामं नयतु मां देवः किमर्थेनात्मनो हि मे दीनेञ्जीवता दुःखम् अनेन विधुरायुषा कथं त्वजातपक्षस्तान्
मात्रहीनान् विभर्म्यहम् मन्दभाग्याः प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विलपन्तमारात् विप्रावियोगातुरमश्रुकण्ठम् स एव तं शाकुनिकः शरेण विव्याधकालप्रहितो विलीनः एवं यूयमपश्यन्त्य आत्मापायमबुद्धय नैनं प्राप्स्यत शोचन्त्य पतिं वर्षशतैरपि हिरण्यकशिपुरुवाच बालं एवं प्रवदति सर्वे विस्मितचेतसः ज्ञातयो मे निरे सर्व मनित्यमयथोत्थितं यम एतदुपाख्याय तत्रैवान्तरधीयत ज्ञातयोऽपि सुयज्ञस्य चक्रुर्यत्साम्परायिकम् ततः शोचतमायूयं परं चात्मानमेव च क आत्मा कः परो वात्र स्वीयः पारख्य एव वा स्वपराभिनिवेशेन विज्ञानेन देहिना नारद उवाच इति दैत्यपतेर्वाक्यम् दितिराकण्य शुष्णुषा पुत्रशोकं क्षणान् त्यक्त्वा तत्त्वे चिन्तमधारयत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे इतिशोकापनयनं नाम द्वितीयोऽध्यायः अथ तृतीयोऽध्यायः नारद उवाच हिरण्यकशिपुराजन् जेयमजरामरम् आत्मानाम प्रतिद्वन्द्व मेकराजं व्यधित्सत स ते पे मन्दरौद्राण्यां तपः परमदारुणम् ऊर्ध्वबाहुर्नभो दृष्टिः पादङ्गुष्ठाशितावनिः जटाधीति भीरे जे संवर्तार्क इवांशुभिः तस्मिंस्तपस्तप्यमाने देवास्थानानि भेजिरे तस्य मूर्ध्नः समुद्भूतः स धूमोऽग्नितपोमयः तिर्यगूर्ध्वमधो लोकान् तपद्वीषगीरितः चक्षुभुर्नद्युदन्त्वन्तः सद्वीपादृचालभुः निपेतुः सग्रहास्तार जज्ज्वलुश्च दिशो दश तेन तप्ता दिवं त्यक्त्वा ब्रह्मलोकं ययुः शुराः धात्रे विज्ञापयामासुर्देवदेव जगत्पते दैत्येन्द्र तपसा तप्ता दिवि स्थातुं न शक्नुमः तस्य चोपशमः स्भूमन् विधेहि यदि मन्यसे लोका न यावन्न क्षयन्ति बलिहारास्तवाभिभुः तस्यायां किल सङ्कल्पश्चरतो दुश्चरं तपः श्रूयतां की न विदितस्तवाथापि निवेदितः सृष्ट्वा चराचरमिदं तपोयोगसमाधिना अध्यास्ते सर्वधिष्णेभ्यः परमेष्ठि निजासनं ददहं वर्धमानेन तपोयोगसमाधिना कालात्मनोश्च नित्यक्त्वात् साधयिष्ये तथात्मनः अन्यथेदं विधास्येऽहं यथा पूर्वममोजसा किमन्ये कालनिर्धूतेः कल्पान्ते वैष्णवादिभिः इति शुश्रुमनिर्बन्धं तपः परममास्थितः विधत्स्वानन्तरं युक्तं स्वयं त्रिभुवनेश्वर तवासनं द्विजगवां पारमेष्ठं जगत्पते भवाय श्रेयसे भूत्यै क्षेमाय विजयाय च इति विज्ञापितो देवैर्भगवानात्मभुर्निप परीतो भृगुदक्षाद्यैर्ययो दैत्यैश्वराश्रमम् न ददर्श प्रतिच्छन्नं वल्मीकतृणकीचकेः पिपीलिकाभिराचीर्णं देष्टत्वङ्गमांशोणितं तपन्तं तपसा लोकान् यथा भ्रापिहितं रवें विलक्ष्य विस्मितः प्राह प्रहसन् हंसवाहनः ब्रह्मोवाच उत्तिष्ठोत्तिष्ठ भद्रं ते तपः सिद्धोऽसि काश्यप
वरदो हमनुप्राप्तो व्रियतामिप्सितो वरः अद्राक्षमहमेतत्ते हृत्सारं महदभुतं दंशभक्षितदेहस्य प्राणाय स्थितिस्वेरते नेतत्पूर्वर्षचक्रूर्न करिष्यन्ति चापरे निरम्बुर्धारयेत् प्राणान् को वै दिव्यसमाशतम् व्यवसायेन तेनेन दुष्करेण मनस्विना तपोनिष्ठेन भवता जितो हन्दिति नन्दन ततस्तः आशिषः सर्वः ददाम्यसुरपुङ्गव मर्त्यस्य ते अमर्त्यस्य दर्शनं नाफलं मम इत्युक्त्वादिभवो देव भक्षिताङ्गं पिपीलिके कमण्डलो जलेनोक्ष दिव्येनामोघराधसा स तत्कीचकवल्मीकात् सह ओजो बलान्वितः सर्वावयवसम्पन्नो वज्रसन्हननो युवा उत्थिस्तस्तप्त हेमाभो विभावसुरिवैधसः स निरीक्षाम्बरे देवं हंसवाहमवस्थितं न नाम शिरसा भूमौ तद्दर्शनमहोत्सवः उत्थाय प्राञ्जले प्रभ्न ईक्षमाणो दृशा विभुं हर्षाशुपुलकोद्भेदो गिरागद्गदयाघृणात् हिरण्यकशिपुरुवाच कल्पान्ते कालसृष्टेन योऽन्धेन तमसावृतम् अभिव्यनगजगदिदं स्वयं ज्योतिस्वरोचिसा आत्मना त्रिभृता चेदं सृजत्यवतिलुम्पते रजः सत्त्वतमो धाम्ने पराय महते नमः नम आद्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणेन्द्रियमनोबुद्धि विकारैर्व्यक्तिमीयुषे त्वमीशिषे जगतस् तस्थुकश्च प्राणेन मुख्येन पतिः प्रजानां चित्तस्य चित्तेर्मन इन्द्रियाणां पतिर्महान् भूतगणाशयेशः त्वं सप्ततन्तून वितनोऽसि तन्वा तय्या चातुर्होत्रकविद्यया च त्वमेक आत्मात्मवता मनादिर्नन्तपारः कविरन्तरात्मा त्वमेव कालो निमिषो जनानाम् आयुर्लवाद्या वयवैक्षिणोषि कूटस्थ आत्मा परमेष्ठ यजो महांस् त्वं जीवलोकस्य च जीव आत्मा त्वतः परं नापरमप्यनेज तेजच्च किञ्चिद्व्यतिरिक्तमस्ति विद्यः कलास्ते तनवश्च सर्वा हिरण्यगर्भोऽसि बृहत्त्रिपृष्ठः व्यक्तं विभोस्थूलमिदं शरीरम् येनेन्द्रिपाणं मनोगुणास्त्वं पुंक्षेक्षितो धामनिपारमेष्ठे अव्यक्त आत्मा पुरुषः पुराणः अनन्ताव्यक्तरूपेण येनेदमखिलं ततं चिदचिच्छक्तियुक्ताय तस्मै भगवते नमः यदि दास्यश्च भिमतान् वरान्मे वरदोत्तम भूतेभ्यस्त्वदिसृष्टेभ्यो नृत्यरमाभुन्मम प्रभो नान्तर्बहिर्दिवानक्तम् अन्यस्मादपि चायुधे न भूमो नाम्बरे मृत्युर्न नरैर्न मृगैरपि व्यसुभिर्वा सुमद्भिर्वा सुरासुरमहोरगेः अप्रतिद्वन्द्वतां युद्धे एकपत्यं च देहिनां सर्वेषां लोकपालानां महिमानं यथात्मनः तपोयोगप्रभावाणां यन्न रिष्यति कर्हि चेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे हिरण्यकशिपोर्वरयाचनं नाम तृतीयोऽध्यायः अथ चतुर्थोऽध्यायः नारद उवाच एवं वृतः सतधृतिर्हिरण्यकशिपोरथ प्रादात्त तपसा प्रीत वरांस्तस्य सुदुर्लभान् ब्रह्मोवाच ताते मे दुर्लभा पुंसां यान वृणीषे वरान् मम तथापि वितराम्यङ्ग वरान् यदपि दुर्लभान् ततो जगाम भगवान् मोघानुग्रहो विभुः पूजितो सुरवर्येण स्तूयमाना प्रजेश्वरेः
एवं लब्धवरो दैत्यो विप्रद्धे ममयं वपुः भगवत्यकरो द्वेषं भ्रातुर्वधमनुस्मरन् सविजित्य दिशः सर्वा लोकांश्च त्रीन महासुरः देवासुरमनुष्येन्द्रान् गन्धर्वगरुडोरगान् सिद्धचारण विद्याध्रा नृषीन पितृपतीन् मनून् यक्षरक्षापि साचेषान् प्रेतभूतपतीनथ सर्वसत्त्वपतिं जित्वा वशमानीय विश्वजित् जहार लोकपालानां स्थानानि सह तेजसा देवोद्यानश्रिया दुष्टम् अध्यास्ते स्म त्रिविष्टपम् महेन्द्रभवनं साक्षात् निर्मितं विश्वकर्मणां त्रैलोक्यलक्ष्म्यायतनम् अध्युवाशाखिलर्धिमत् यत्र विद्रुमसोपाना महामारकता भुवः यत्र स्फाटिककुड्यानि वैदुर्यस्तम्भपङ्क्तयः यत्र चित्रवितानानि पद्मरागासनानि च पयः फेन निभासय्या मुक्तादामपरिच्छदाः पूजद्भिर्नूपुरैर्देव्यः सप्तयन्त्य इतस्ततः रत्नस्थीलीषु पश्यन्ति सुदतिः सुन्दरं मुखम् तस्मिन् महेन्द्रभवने महाबलो महामना निर्जितलोक एकराट् रेमेऽभिवन्द्याङ्घ्रियुगः सुरादिभिः प्रतापितैरुर्जितचण्डशासनः तमङ्गमत्तं मधुनोरुगन्धिना विवृत्ततां राक्षमशेषधिष्ण्यपाः उपासतोपायनपाणिभिर्विना त्रिभिस्तपोयोगबलौजसाम्पदं जगुर्महेन्द्रासनमोजसा स्थितं विश्वावसुस्तुम्बुरुरस्मदादयः गन्धर्वसिद्धऋषयोस्तु वन्मुहुर्विद्याधरा अप्सरसश्च पाण्डव स एव वर्णाश्रमभिः क्रतुभिर्भूरदक्षिणे युज्यमानो हविर्भागन् गृहीतस्वेन तेजसा अकृष्ट पच्या तस्य सीतप्तद्वीपवतीमहे तथा कामदुघाद्यौस्तु नानाश्चर्यपदं नभः रत्नाकराश्च रत्नोघास्तत्पत्न्यश्च हुरुर्मिभिः क्षारशीधुघृतक्षोत्र दधिक्षीरामृतोदकाः शैलाद्रोणीभिराक्रीडं सर्वर्तुषु गुणान्द्रुमाः दधार लोकपालानाम् एक एव पृथग्गुणान् स इत्थं निर्जितककुबे कराडविषयान् प्रियान् यथोपजोसं भञ्जान नातृप्यदि जितेन्द्रियः एवमैश्वर्यमत्तस्य दृप्तस्योच्छास्त्रवर्तिनः कालो महान् व्यतीयाय ब्रह्मशापमुपेयुषः तस्योग्रदण्डसंविघ्नाः सर्वे लोकाः सपालकाः अन्यत्रालब्धशरणाः शरणं ययुरच्युतं तस्यै नमोऽस्तु काष्ठेयै यत्रात्मा हरिरीश्वरः यद्गत्वा न निवर्तन्ते शान्ता सन्न्यासिनो मलाः इति ते संयतात्मानः समाहितधियो मलाः उपतस्थुर्षिकेशं विनिद्रावायुभोजनाः तेषामाविरभुद्वाणि अरूपामेघनिष्वना सन्नादयन्ति ककुभः साधूनामभयङ्करे मा भैष्टा विबुधश्रेष्ठाः सर्वेषां भद्रमस्तु वः मद्दर्शनं हि भूतानां सर्वश्रेयोपपत्तये ज्ञानमेतस्य दौरात्म्यं दैतेयापदसदस्य च तस्य शक्तिं करिष्यामि कालं तावत् प्रतीक्षत यदा देवेषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्वेषः स वा आशु विनश्यति निर्वैराय प्रशान्ताय स्वसुताय महात्मने प्रह्लादाय यदा दुर्येद् धनिष्येऽपि वरोर्जितम्
नारद उवाच इत्युक्ता लोकगुरुणा संप्रणम्य दिवौकसः न्यवर्तन्त गतोद्वेगा मे निदे चासुरं हतम्। तस्य दैत्यपते पुत्रा चत्वार परमाद्भुताः प्रह्लादो भुन्महास्तेषां गुणैर्महदुपासकः ब्रह्मण्यः शीलसम्पन्नः सत्यसन्धो जितेन्द्रियः आत्मवत् सर्वभूतानाम् एकः प्रियसुहृत्तमः दासवत्सनतार्याङ्ग धृपितृवदिनवत्सलः भातृवत्सदृशे स्निग्धो गुरुष्वीश्वरभावनः विद्यार्थरूपजन्माढ्यो मानस्तम्भविवर्जितः नोद्विग्नचित्तो व्यसनेषु निःस्पृहः श्रुतेषु दृष्टेषु गुणेष्व वस्तुदृक् दातेन्द्रियप्राणशरीरधिः सदा प्रशान्तकामो रहितासुरोऽसुरः यस्मिन्महद्गुणा राजन् गृह्यन्ते कविभिर्मुहुः न ते धुनापि धीयन्ते यथा भगवतीश्वरे यं साधुगाथा सदसि रिपवोऽपि सुरा नृप प्रतिमानं प्रकुर्वन्ते किमुतान्ये भवादृशाः गुणैरलमसङ्ख्येयैर्महात्म्यं तस्य सूच्यते वासुदेवे भगवते तस्य यस्य नैसर्गिकी रतिः न्यशतक्रीडनको बालो जडवत्तनमनस्तया कृष्णग्रहगृहीतात्मा न वेदज्जगदीदृशम् आसीनः पर्यटन् नक्ष्णन् शयानः प्रपिबन् ब्रुवन् नानुसन्धत्त एतानि गोविन्दपरिरम्भितः क्वचिद्रुदति वैकुण्ठ चिन्ता शबलचेतनः क्वचिद्धसति तच्चिन्ता ह्लाद उद्गायति क्वचित् नदति क्वचिदुत्कण्ठ विलज्जो नृत्यति क्वचित् क्वचित् भावनायुक्तस्तन्मयो नुचिकारः क्वचिदुत्पुलकस्तूष्णी मास्ते संस्पर्शनिर्वृतः अस्पन्दप्रणयानन्द सलिला मिलिते क्षणः स उत्तमश्लोकपदारविन्दयो निषेवया किञ्चन सङ्गलब्धया तन्वन् परां निवृत्तमात्मनो मुहुर्दु सङ्गदीनान्यमनसमं व्यधात् तस्मिन् महाभागवते महाभागे महात्मनि हिरण्यकशपुराजन् करो दधमात्मजे युधिष्ठिर उवाच देवर्षयेतमिच्छाम वेदितुं तव सुव्रत यदात्मजाय शुद्धाय पिता दात साधवे ह्यघम् पुत्रान् विप्रतिकूलान् स्वान् पितरः पुत्रवत्सलाः उपालभन्ते शिक्षार्थं नैवाघमपरो यथा किमुतानुवसान् साधूस्तादृशान् गुरुदेवतान् एतत्कौतूहलं ब्रह्मन् अस्माकं विदमं प्रभो पितुः पुत्राय यद्वेष मरणाय प्रयोजितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कंधे प्रह्लाद चरिते चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः। नारद उवाच पौरोहित्याय भगवान् कृतः काव्य किलासुरे संडामर्को सुतो तस्य दैत्यराजगृहान्तिके तौ राज्ञा प्रापितं बालं प्रह्लादं नयकोविदम् पाठयामासतो पाठ्या नन्याश्चासुरबालकान् यतत्र गुरुणा प्रोक्तं शुश्रुवेनुपपाठ च न साधु मनसा मेने स्वपरासग्रहाश्रयम् एकदासुरराट्पुत्रम् अङ्कमारोप्य पाण्डव पप्रच्छ कथ्यतां वत्स मन्यते साधु यद्भवान् प्रह्लाद उवाच तत्साधु मन्ये सुरवर्यदेहिनां सदा समुद्विग्नधियामसद्ग्रहात् हित्वात्मपातं गृहमन्धकूपं वनं गतो यद्धरिमाशयेत। नारद उवाच
श्रुत्वा पुत्र गिरो दैत्यः परपक्ष समाहिताः जहास बुद्धिर बालानां विद्यते परबुद्धिभिः सम्यक् विधारयतां बालो गुरुगेः द्विजातिभिः विष्णुपक्षे प्रतिच्छन्नैर्न भिद्येतास्य धीर्यथा गृहमानीतमाहूय प्रह्रादं दैत्ययाजकाः प्रशस्य सलक्षण्या वाचा समपृच्छन्त सामभिः वत्स प्रह्राद भद्रं ते सत्यं कथय मामृषा बालानति कुतस्तुभ्यं एष बुद्धिर्विपर्ययः बुद्धिभेद परकृत उताहोते स्वतो भवत् भण्यतां सोतु कामानां गुरुणां कुलु नन्दन प्रह्राद उवाच स्वः परश्चेत्य सद्ग्राहः पुंसां यन्मायया कृतः विमोहित धियां दुष्टस्तस्मै भगवते नमः स यदानुव्रतः पुंसां पशुबुद्धिर्विभिद्यते अन्य एष तथान्योऽहम् इति भेदगता सते स एष आत्मा स्वपरेत्य बुद्धिभिर्दुरत्ययानुक्रमणो निरूप्यते मुह्यन्ति यद्वर्तमनिवेदवादिनो ब्रह्मादयो हेषभिनत्ति मे मतिम् यथा भ्राम्यतयो ब्रह्मन् स्वयमाकर्षसन्निधो तथा मे भिद्यते चेतश्चक्रपाणेरयदृच्छया नारद उवाच एतावब्राह्मणायोक्त्वा विरराम महामतिः तं निर्भत्स्यार्थ कुपितः स दीनो राजसेवकः आनीयेतामरे वेत्रम् अस्माकमयस्करः कुलङ्गारस्य दुर्बुद्धेर्चतुर्थोऽस्योदितो दमः दैतेयचन्दनवने जातोऽयं कण्ठकद्रुमः यन्मूलोन्मूलपरशोर्विष्णोर्नालायतोर्भकः इति तं विविधोपायैर्भिषयस्तर्जनाद्भिः प्रह्रादं ग्राहयामास त्रिवर्गस्योपपादनं तत् एनं गुरुर्ज्ञात्वा यातज्ञेयचतुष्टयं दैत्येन्द्रं दर्शयामास मातृमिष्टमलङ्कृतं पादयोः पतितं बालं प्रतिनन्द्याशिशासुरः परिस्वज्य चिरं दोर्भ्यां परमामापनिर्वृतम् आरोप्याङ्कमवघ्राय मूर्धन्यश्रुकलाम्बुभिः आसिञ्चन् विकसद्वक्त्रम् इदमाह युधिष्ठिर हिरण्यकशिपुरुवाच प्रह्रादानुच्यतां तात स्वधीतं किञ्चिदुत्तमं काले नेतावता युष्मन् तदशिक्षद्गुरोर्भवान् प्रह्राद उवाच श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यमात्मनिवेदनम् इति पुंसार्पिता विष्णो भक्तिश्चेन्नवलक्षणा क्रियते भवत्यद्धा तन्मन्येऽधीतमुत्तमम् निशम्यैतत्सुतवचो हिरण्यकशिपुस्तदा गुरुपुत्रमुवाचेदं दृशा प्रस्फुरिताधरः ब्रह्मबन्धो किमेतत्ते विपक्षं श्रयता सता असारं ग्राहितो बालो ममानादृत्य दुर्मते सन्ति ह्या साधवो लोके दुर्मेत्राश्छद्मवेषिणः तेषामुदेत्य घ्रं काले रोगः पातकिनामिव गुरुपुत्र उवाच न मत्प्रणीतं न परप्रणीतं सुतो वदेत्येष तवेन्द्रशत्रो नैसर्गिकीयं मतिरस्य राजन् नियच्छमन्युं कददास्ममानः नारद उवाच गुरुणेवं प्रति प्रोक्तो भूय आहासुरः सुतं न चेद्गुरुमुखीयं ते कुतो भद्रा सती मतिः प्रह्राद उवाच मतिर्न कृष्णे परतः स्वतो वा मिथोऽभिपद्येत गृहव्रतानाम् अदान्तगोभिर्विशतां तमिश्रं पुनः पुनश्चर्वितचर्वणानाम् न ते विदो स्वार्थगतिं हि विष्णुं दुराशया ये बहिरर्थमानिनः।
अंधा यथान्धैरुपनीयमाना वाची सतन्त्या मुर्दां निबद्धा नेषां मतिस्ता वधुरुक्रमाङ्घ्रि स्पृशन्त्यनर्थापगमो यदर्थ महीयसां पादरजोऽभिषेकं निष्किञ्चनानां न वृणीत यावत् इत्युक्तो परतं पुत्रं हिरण्यकशिपुरुषा अन्धे कृतात्मा सोत्सं गान्निरश्यत महीत्यले आहामर्षुरुसाविष्टः कषायी भूतलोचनः वध्यतामा स्वयं वध्यो निःसारयत नेन्द्रिताः अयं मे भ्रातृहासोऽयं हित्वा स्वान् सुहृदोद्धमः पितृव्यहन्तुर्यः पादो विष्णोर्दासवदर्चित विष्णोर्वासाध्वसौ किं नो करिषत्यसमञ्जसः सौहृदं दुस्त्यजं पुत्र रहाद्य पञ्चहायनः परोऽप्यपत्यं हितकृद्यथौषधम् स्वदेहजोऽप्यामयवत्सुतो हितः छिन्द्या तदङ्गं यदुतात्मनो हितं शेषं सुखं जीवति यद्विवर्जनात् सर्वैरूपायैर्हन्तव्यः शम्भो जशयनासने सुहिल्लङ्गधरः शत्रुर्मनुदृष्टमिवेन्द्रियं नैरितास्ते समादिष्टा भर्त्रा वै शूलपाणयः तिग्मद्रष्टकराल्लायास्ताम्रश्मश्रुसुरोरुहा नन्दतो भैरवान्नादांश्छिन्दे भिन्धीतिवादिनः आसिनं चाहनं शूलः प्रह्लादं सर्वमर्मसु परे ब्रह्मण्यनिर्देश्ये भवत्यखिलात्मनि युक्तात्मन्यफला आसन् पुण्यस्येव सतक्रियाः प्रायसे पहते तस्मिन् दैत्येन्द्रपरिशङ्कितः चकार तद्धोपाया निर्बन्धेन युधिष्ठिर दिग्जैरदन्दशूकैश्च अभिचारवपातने मायाभिसन्निरोधैश्च गरदानैरभोजने हिमवायग्निशलिलैः पर्वताक्रमणैरपि न शशाक यदा हन्तुम् अपापमसुरः सुतं चिन्तां दीर्घतमां प्राप्तस्तत्कर्तुं नाभ्यपद्यत एष मे बह्वसाधुक्तो वधोपायाश्च निर्मिताः तैस्तैर्द्रोहैर्रसधर्मैर्मुक्तः स्वेनैव तेजसा वर्तमानो विदूरैव बालोऽप्यजडधीरयं न विस्मरति मे नार्यं सूनः शेप इव प्रभुः अप्रमेयानुभावोऽयं कुतश्चिद्भयमोपरः नूनमेतद्विरोधेन मृत्युर्मे भविता न वा इति तं चिन्तया किञ्चिन् म्लानश्रियमधोमुखं षण्डामर्कावोशनशौ विविक्त इव होचतुः जितं त्ययेकेन जगत्त्रयं भ्रुवोर्विजृम्भणस्त्रस्तसमस्तधिष्णयपम् न तस्य चिन्त्यं तव नाथ चक्ष्महे न वै शिशूनां गुणदोषयः पदम् इमं तु पाशैर्वरुणस्य बद्ध्वा निधेहि भीतो न पलायते यथा बुद्धिश्च पुंसो वयसार्यसेवया यावद्गुरोर्भार्गव आगमिष्यति तथेति गुरुपुत्रोक्त मनुज्ञायेदमब्रवेत् धर्मायश्योपदेष्टव्या राज्ञं ये गृहमेधिनां धर्ममर्थं च कामं च नितरां चानुपूर्वशः प्रह्रादायो चतुराजन् प्रसृतावनताय च यथा त्रिवर्गं गुरुभिरात्मने उपशिक्षितं न साधुमेने तच्चिक्षां द्वन्द्वारामोपवर्णितां यदाचार्यः परावृत्तो गृहमेधीयकर्मसु वयस्येर्बालकेयस्तत्र सोपहूतः कृतक्षणेः अथ तांशलक्ष्ण्यावाच प्रत्याहूय महाबुधः उवाच विद्वांस्तन्निष्ठां कृपया प्रहसन्निव ते तु तद्गौरवात् सर्वे त्यक्तक्रीडापरिच्छदाः बाला न दूषितधियो
द्वन्द्वारा मेरिते हिते पर्युपासत राजेन्द्र तन्यस्त हृदये क्षणा तानाह करुणो मैत्रो महाभागवतो सुरः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कंधे प्रह्लादानुचरिते पंचमोध्यायः। अथ षष्ठोध्यायः। प्रह्लाद उवाच कौमार आचरेत् प्राज्ञो धर्मान् भागवतानिह दुर्लभं मानुषं जन्म तदप्यध्रुवमर्थदं यथा हि पुरुषस्येह विष्णुः पादोपसर्पणं यदेश सर्वभूतानां प्रियः आत्मेश्वरः स्वहेत् सुखमेन्द्रियकं दैत्या देहयोगेन देहिनां सर्वत्र लभ्यते दैवा यथा दुःखमयत्न ततः। एतैर्द्वादशभिर्विद्वान् आत्मनो लक्षणैः परैः अहं ममेत्य सद्भावं देहादौ मोहजं त्यजेत्। स्वर्णं यथा ग्रावसु हेमकारः क्षेत्रेषु योगैस्तदभिज्ञ आप्नुयात् क्षेत्रेषु देहेषु तथात्मयोगैर्रध्यात्मविद् ब्रह्मगतिं लभेत। अष्टौ प्रकृतयः प्रोक्तास्त्रय एव हि तद्गुणाः विकारा षोडशाचार्यैः पुमानेकः समन्वयात् देहस्तु सर्वसंघातो जगत्तस्थुरिति द्विधा अत्रैव मृग्यः पुरुषो नेति नेतीत्यतत्तजन् अन्वयव्यतिरेकेण विवेकेनोषतात्मना सर्गस्थानसमाम्नाय विमृशद्भिरसत्वरैः बुद्धिर्जागरणं स्वप्नः सुषुप्तिरिति वृत्तयः तायेनेवानुभूयन्ते सोऽध्यक्षः पुरुषः परः। एभस्त्रीवर्णे पर्यस्तैर्बुद्धिर्भेदे क्रियोद्भवः स्वरूपमात्मनो बुद्धेत् गन्धर्वायुमिवान्वयात् एतद्वारो हि संसारो गुणकर्म निबन्धनः अज्ञानमूलो पार्थोऽपि पुंसः स्वप्न इवेश्यते। तस्माद्भवद्भिः कर्तव्यं कर्मणां त्रिगुणात्मनां बीजनिर्हरणं योगः प्रवाहो परमो धियः तत्रोपायसहस्राणामयं भगवतोदितः। यदीश्वरे भगवते यथा ये रञ्जसा रतिः गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च सङ्गेन साधुभक्तानाम् ईश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहृद्यानात् तदिलिङ्गेर्क्षाणहणादिभिः। हरिः सर्वेषु भूतेषु भवानास्त ईश्वरः इति भूतानि मनसा कौमस्तेः साधु मानयेत्। एवं निर्जितषड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवते यया संलभते रतिम् निशम्य कर्माणि गुणान् तुल्यान् वीर्याणि नीलातनुभिकृतानि यदाति हर्षोत्कुलगाश्रुमुद्गदम् रोत्कण्ठ उद्गायति रोति नित्यति। यदा ग्रहग्रस्त इव क्वचिद्ध सत्या क्रन्दते ध्यायति वन्दते जनम् मुहु स्वसन् भक्ति हरे जगत्पते नारायणेत्यात्ममुक्तिर्गतत्रपः तदा पुमान्मुक्त समस्त बन्धनस्तद्भावभावानुकृताशया कृतिः निर्दग्ध बीजानुशयो महीयसा भक्तिप्रयोगेण समेत्य धोक्षजम् अधोक्षजालाम्भमिहाशुभात्मनः शरीरिणः संसितिचक्रशातनम् तद्ब्रह्मनिर्वाणसुखं विदुर्बुधास्ततो भजद्वं हृदये हृदीश्वरम्। कोटिप्रयासो सुरबालका हरेर्रूपासने स्वे हृदि चित्रवत्सतः स्वस्त्यात्मना सख्युरशेषदेहिनां सामान्यतः किं विषयोपवादने दायः कलत्रं पशवः सुतादयो गृहामहि कुञ्जरकोशभूतयः सर्वेऽथ कामाः क्षणभङ्गुरायुषः कुर्वन्ति मर्त्यस्य कियत् प्रियञ्चला।
एवं हि लोकः क्रतो भीकृता अमि क्षयिष्णवः साति सयान निर्मला तस्माद् दृष्ट श्रुत दूषणं परं भक्त्यैकयेशं भजतात्मलब्धये यदध्यर्येह कर्माणि विद्वान्मान्यसकृन्नरः करोत्यतो विपर्यासम् अमोघं विन्दते फलम् सुखाय दुःखमोक्षाय संकल्प इह कर्मणि सदा प्रोति हया दुःखम् अनिहाय सुखावृतः कामन् कामयते काम्यैर्यदर्थमिह पुरुषः स वै देहस्तु पारक्य भंगुरो यातु पैति च किमु व्यवहितापत्य दारागाद्रधनादयः राज्यं कोस गजामात्य भित्याप्ता ममतास्पदः किमेतेरात्मनत्तुच्छेः सह देहेन नश्वरेः अनर्थैरर्थसङ्काशैर्नित्यानन्दमहोदधेः निरूप्यतामिह स्वार्थः कियान् देहभृतोऽसुराः निषेकादिष्वस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देहि देहेनात्मनुर्वर्तिना कर्मभिस्तनुते देह मुभयं तद्विवेकतः तस्मादर्थाश्च कामाश्च धर्माश्च यदपाश्रयाः भजतानि हयात्मान मनीह हरिमीश्वरं सर्वेषामपि भूतानां हरिरात्मेश्वरः प्रियः भूतैर्महद्भिस्वकृतेः कृतानां जीवसंज्ञितः देवासुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन् मुकुन्दचरणं स्वस्तिमान् स्याद् यथा वयं नालं द्विजत्वं देवत्वं ऋषित्वं वासुरात्मजाः प्रीणनाय मुकुन्दस्य न वृतं न बहुज्ञता न दानं न तपो नेज्य न शौचं न व्रतानि च प्रियते मलया भक्त्या हरिरन्यद विडम्बनं ततो हरो भगवते भक्तिं कुरुत दानवाः आत्मोपम्येन सर्वत्र सर्वभूतात्मनीश्वरे दैतेया यक्षरक्षांसि स्त्रियः शूद्रा व्रजोकसः खगा मृगाः पापजीवाः सन्ति हच्युततां गताः एतावानेव लोकेऽस्मिन् पुंसः स्वार्थः परस्मृतः एकान्तभक्तिर्गोविन्दे यत्र सर्वत्र तदीक्षणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कंधे प्रह्लादानुचरिते दैत्यपुत्रानुशासनं नाम सप्तमोऽध्यायः अथाष्टमोऽध्यायः नारद उवाच अथ दैत्यसुताः सर्वे श्रुत्वा तदनुवर्णितं जगृहुर्निबध्यत्वान् एव गुर्वनुशिक्षितम् अथाचार्यसुतस्तेषां बुद्धिमेकान्तसंस्थिताम् आलक्ष्यभीतस्त्वरितो राज्ञ आवेदयत्यथा श्रुत्वा तदप्रियं दैत्यौ दुःसहं तनयानयम् कोपावेशचलद्गत्रः पुत्रं हन्तु मनो दधे क्षिप्त्वा पुरुषया वाच प्रह्लादमतदर्हणम् आहेक्षमाणः पापेन तीरश्चीनेन चक्षुषा प्रश्रयावनतं दान्तं बद्धाञ्जलिमवस्थितं सर्पः पदाहत इव स्वस्सन् प्रकृतदारुणः हे दुर्विनीतमन्दात्मन् कुलभेदकराधम स्तब्धं मच्छासनोद्धूतं नैष्येत्वाद्ययमक्षयम् क्रुद्धस्य यस्य कम्पन्ते त्रयो लोकाहमसहेश्वराः तस्य मे भीतवन्मूढ शासनं किं बलोत्यगाः प्रह्लाद उवाच न केवलं मे भवतश्च राजन् स वै बलं बलिनां चापरेषां परे परे मे स्थिरजङ्गमाये ब्रह्मादयो येन वशं प्रणीताः स ईश्वरः काल उरुक्रमोऽसा भोजः सह सत्त्वबलेन्द्रियात्मा स एव विश्वं परमा स्वभक्तिभिः सृजत्यवत्यत्यगुणत्रयेशः
जय्यासुरं भावमिमं त्वमात्मनः समं मनोधत्स्व न सन्ति विद्विषः ऋते जितादात्मन उत्पस्थितात् तद्धिह्यनस्तस्य महत्समर्हणम् दस्यून पुरा क्षण विजित्य लुम्पत मन्यन्त एके स्वजिता दिशो दश जिदात्मनोज्ञस्य समस्य देहिनां साधो समूह प्रभवा कुतः परे त्यक्त्वं तं मर्तु कामोसे योतिमात्रं विकथसे मुमूर्षूणां हि मन्दात्मान् ननुश्चुर्विप्लवाग्गिरः यस्त्वया मन्दभाग्योक्तो मदन्यो जगदीश्वरः क्वासो यदि स सर्वत्र तस्मास्तम्भे न दृश्यते सोऽहं विकथमानस्य शिरः का यद्धरामि ते गोपायेत हरिस्त्वाद्य यस्ते शरणमीप्सितम् एवं दुरुक्तैर्मुहुरर्दयन्नृषा सुतं महाभागवतं महासुरः खंगं प्रगृह्योत्पतितो वरासनात् स्तंभं तताडातिबलस्वमुष्टिना तदैव तस्मिन्निनदो तिभीषणो बभूव येनाण्डकटाहमस्फुटत् यं वै स्वधिष्ण्योपगतं त्वजादयः श्रुत्वा स्वधामाप्ययमङ्गमे निरे स्वविक्रमन् पुत्रवधेप्स्वरोजसा निशम्य निर्भ्रादमपूर्वमद्भुतम् अन्तः सभायां न ददर्श तत्पदं वितत्र सूर्येण सुरारियूपथा सत्यं विधातुं निजभृत्यभाषितं व्याप्तिं च भूतेष्वखिलेषु चात्मनः अदृश्यतात्यद्भुतरूपमुद्वहन् स्तम्भे सभायां न मृगं न मानुषम् स सत्त्वमेनं परितोऽपि पश्यन् स्तम्भस्य मध्यादनुर्जिहानम् नायं मृगो नापि नरो विचित्र महो किमेतन्निमृगेन्द्ररूपम् मीमांसमानस्य समुत्थितोग्रतो नृसिंहरूपस्तदलं भयानकम् प्रतप्तचामीकरचण्डलोचनं स्फुरत्तटाके सरजिम्भिताननम् करालद्रष्टं करवालचञ्चलः क्षुरान्तजिह्वं भ्रिकुटीमुखोल्बणम् स्तब्धोर्ध्वकर्णं गिरिकन्दराद्भुत व्यत्याशनासं हनुभेदभीषणम् दिविस्त्रिषत्कायमदीर्घपीवर ग्रीवोरुवक्षस्थलमल्पमध्यमम् चन्द्रांशुगोरैश्छुरितं तनूरुहैर् विश्वग्भुजानीकशतं नखायुधं दुरासदं सर्वनिजेतरायुध प्रवेकविद्राविददैत्यदानवं प्रायेण मेयं हरिणोरुमायिना वधस्मृतोऽनेन समुच्यतेन किम् एवं ब्रुवस्त्वभ्यपतद्गदायुधो नदन्निसिंहं प्रति दैत्यकुञ्जरः अलक्षितोऽग्नौ पतितः पतङ्गमौ यथा निसिंहोऽजसि सोऽसुरस्तदा न तद्विचित्रं खलु सत्त्वधामनि स्वतेजसायो नुपुरापि वत्तमः ततोऽभिपद्याभ्यहनन्महासुरो रुसा निसिंहं गदयोरुवेगया तं विक्रमन्तं सगदं गदाधरो महोरगं तार्क्ष्यसुतो यथा ग्रहीत् स तस्य हस्तोल्कलितस्तदासुरो विक्रीडतो यद्वदहिर्गरुत्मतः असाध्वमन्यन्त हृतौ कसोमरा घन्नच्छदा भारत सर्वधिष्ण्यपाः तं मन्यमानो विजवीर्यशङ्कितम् यद्धस्तमुक्तो निहरिं महासुरः पुनस्तमासज्जत खङ्गचर्मणि प्रगृह्य वेगेन जितश्रमो मृधे तं शेन वेगं शतचन्द्रवर्त्मा भिश्चरन्तमच्छिद्रमुपर्यधो हरे कृत्वाट्टहासं खरमुस्तनोल्बणं निमीलिताक्षं जगृहे महाजवः विश्वस्फुरन्तं ग्रहणातुरं हरिर्व्यालो यथा कुङ्कुलिशाक्षतत्वचं द्वायुरापात्य ददारलीलया नखैर्यथा हिं गरुडो महाविषम्
संरम्भ दुष्प्रेक्ष कराल लोचनो व्यात्ताननान्तं विलिहन् स्वजिह्वया अश्रिल्लवाक्तारुण केसरानो यथान्त्रमाली द्विपहत्यया हरे नखाङ्कुरोत् पाटित हृत्सरोरुहं विसृज्य तस्यानुचरानुदायुधान् अहं समन्तान्नखशस्त्रपार्ष्णिर्भिर्दोरदण्ड युथोनुपथान् सहस्रशः शटावधूता जलदः परापतन् ग्रहाश्च तद्दृष्टिविमुष्टरोचिषः अम्भोधय स्वासहता विचुक्षुभुर्निर्हादभीतादिगिभिः विचुक्रुषुः ज्योस्तत्सटुक्षिप्तन विमालसङ्कुला प्रोत्सर्पक्षमा च तदतिपीडिता शैला समुत्पेतुरमुष्यरन्हसा तत्तेजसाखं ककुभो नरे जिरे ततः सभायामुपविष्टमुत्तमे निपासने संभृत तेजसं विभुम् अलक्षितद्वैरथमत्यमर्षणं प्रचण्डवक्त्रं न बभाज कश्चन निशम्य लोकत्रयमस्तकज्वरम् तमादिदैत्यं हरिणाहतं मृधे प्रहर्ष वेगोत्कलिताननामुः प्रसूनवर्षैर्ववृषोऽसुरस्त्रियः तदा विमानाबलिभिर्नभस्तलं तदीक्षतां सङ्कुलमासनाकिनां सुरानकादुन्दवयोऽथ जघ्निरे गन्धर्वमुख्याननितुज्जुगहुश्रियः तत्रोपव्रज्य विबुधा ब्रह्मेन्द्रगिरिशादयः ऋषयः पितरः सिद्धा विद्याधर्महोरगाः मन्यवः प्रजानां पतयो गन्धर्वाप्सरचारणः यक्षा किं पुरुषास्तात् वेतालः सिद्धकिन्नरा ते विष्णुपार्षदः सर्वे सुनन्दकुमुदादयः मूर्ध्निबद्धाञ्जलिपुट आशीनं तीव्रतेजसम् ईडिरे नरसार्दूलं नातिदुर्चरः पृथक् ब्रह्मोवाच नमोऽस्म्यनन्ताय दुरन्तशक्तये विचित्रवीर्याय पवित्रकर्मणे विश्वस्य सर्गस्थितिसंयमान् गुणे स्वलीलया सन्धत्ते व्ययात्मने श्रीरुद्र उवाच कोपकालो युगास्तस्ते हतो यमसुरोऽल्पकः तत्सुतं पह्युपसृतं भक्तं ते भक्तवत्सल इन्द्र उवाच प्रत्यानीतः परं भवता त्रायता न स्वभागा दैत्याक्रान्तं हृदयकमलं तद्गृहं प्रत्यबोधे कालग्रस्तं कियदिदमहो नाथ शुश्रूषतां ते मुक्तिस्तेषां नहि बहुमता नारसिंहापरः किम् ऋषय ऊचुः त्वं नस्तपः परममात्थ यदात्मतेजो येनेदमादिपुरुषात्मगतं ससर्ज तद्विप्रलुप्तमनुनाद्य शरण्यपाल रक्षागृहीत वपुषा पुनरन्वमस्थाः पितर ऊचुः श्राद्धानि नोऽधिभुभुजे प्रसभं तनूजैर्दत्तानि तीर्थसमयेऽप्यपि भक्तिलाम्बु तस्योदरान्नखद्विदीर्णवपाद्य आर्च्छत् तस्मै नमो निहरयेऽखिल धर्मगोत्रे सिद्धा ऊचुः यो नो गतिं योगसिद्धमसाधुर् हारासीद योग तपोबलेन नाना दर्पं तं नखैर् निर्ददार तस्मै तुभ्यं प्रणतास्मो नृसिंह विद्याधरा ऊचुः विद्यां पृथक् धारणयानुराद्धां न्यषेधदज्ञो बलवीर्यदृप्तः स येन सङ्खे पशुबद्धतस्तं माया नृसिंहं प्रणतास्म नित्यम् नागा ऊचुः येन पापेन रत्नानि स्त्रीरत्नानि हृतानि नः तद्वक्षः पाटनेनाशां दत्तानन्दनमोऽस्तु ते मनव ऊचुः मनमो वयं तव निदेशकारिणो दितिजेन देवपतिभूतसेतवः भवता खलः स उपसन्धितः प्रभो करवाम ते किमनुसाधि किङ्करान् प्रजापतय ऊचुः
प्रजेशा वयं ते परेशाभिसृष्टा न येन प्रजा वेशजामो निषिद्धा स एष त्वया भिन्न वक्षानुसेते जगन्मङ्गलं सत्त्वमूर्तेऽवतारः गन्धर्वा ऊचुः वयं विभो ते नटनाट्यगायका येनास्तमासादवैर्यबलोजसा कृताः स एष नीतो भवता दशामिमां किमुत्थपथस्थः कुशलाय कल्पते चरणा ऊचुः हरे त्वां हृपङ्कजं भवापवर्गमाश्रिताः यदेश साधुरिच्छय्य स्वत्वयासुरः समापितः यक्ष ऊचुः वयमनुचरमुख्य कर्मभिस्ते मनोज्ञेस्त इह दितिसुतेन प्रापिता वाहकत्वं स तु जनपरितापं तत्कृतं जानता ते नरहर उपनीतः पञ्चतां पञ्चविंश किं पुरुषा ऊचुः वयं किं पुरुषास्त्वं तु महापुरुष ईश्वरः अयं को पुरुषो नष्ट धिक्कृतः साधुभिर्यदा वैतालिका ऊचुः सभासु सत्रेषु तवामलं यशो गीत्वा सपर्यां महतिं लभामहे यस्तां व्यनेशी धृशमे सदुर्जनो दिष्ट्या हतस्ते भगवन्यथामयः किन्नरा ऊचुः वयमीश किन्नरगणास्तवानुगा दितिजेन वृष्टी ममुनानुकारिताः भवता हरे सवृजिनो वसादितो नर सिंहनाथ विभवाय नो भव विष्णुपार्षद ऊचुः अद्ये तद्धरि नररूपमद्भुतं ते दृष्टं नः शरणं सर्वलोकशर्म सोऽयं ते विधिकर ईश विप्र शप्तत्तश्चेदं निधनमनुग्रहाय विद्मः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे प्रह्लादानुचरिते दैत्यराजवधे नृसिंहस्तवो नामाष्टमोऽध्यायः अथ नवमोऽध्यायः नारद उवाच एवं सुरादयः सर्वे ब्रह्मरुद्रपुरःसराः नेपे तोमसकन्मन्यो सन्नम्भं सुदुरासदम् साक्षात् श्रीप्रेषिता देवैर्दृष्ट्वा तन्महद्भुतम् अदृष्टश्रुतपूर्वत्वात् सा नोपेयाय सङ्किता प्रह्लादं प्रेषयामास ब्रह्मवस्थितमन्तिके तात प्रेषमयोपेहि स्वपित्रे कुपितं प्रभुं तथेति शनके राजन् महाभागवतोर्भकः उपेत्य भुविकायेन न नाम भृतिताञ्जले स्वपादमूले पतितं तमर्भकं विलोक्य देवः कृपया परिप्लुतः उत्थाप्य तच्छीण्य दधात कराम्बुजं काला हि वित्रस्तधियां कृताभयम् स तत्करस्पर्शधुताखिलाशुभ सपद्यभिव्यक्तपरात्मदर्शन तत्पादपद्मं हृदि निर्वृतो दधौ धृष्यत्तनुः क्लिन्नहृदश्रुलोचनः अस्तौ सिद्धिरमेकाग्र मनसा सुसमाहितः प्रेम गद्गदया वाच तन्यस्तहृदये क्षणः प्रह्लाद उवाच ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धा सत्त्वैकता नमतयो वचसां प्रभावे नाराधितुं पुरुगुणैर्धुनाऽपि पिप्रुः किं तोष्टुमर्हति समे अरिरुगग्रजास्ते मन्ये धनाभिजनरूपतपः श्रुतो जस्तेजः प्रभाववलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भवत्यातुतोष भगवान् गजयूथपाय विप्रादविषड् गुणयुतादरविन्दनाभ पादारविन्द विमुखाच्छपचं वरिष्ठम् मन्ये ददर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः नैवात्मनः प्रभुरयं निजलाभपूर्णो मानं जनाद विदुषः करुणो वृणीते।
यद्व्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्री तस्मादहं विगत विक्लव ईश्वरस्य सर्वात्मना माहि गृणामि यथा मनीषं नीचो जया गुण विसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन सर्वे हमी विधिकरास्तव सत्वधाम्नो ब्रह्मादयो वयमिवेशयचो द्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारेः तद्यच्छ मन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निवृतिमिताः प्रतियन्ति सर्वे रूपं नृसिंह विभयाय जना स्मरन्ति नाहं विभिम्यजितते तिभयानकाश्य जिह्वार्कनेत्रविकुटीरभसोऽङ्ग्रदष्टात् आन्त्रस्रजः क्षतत्केशरशङ्कुर्कर्ण निर्भ्रादभीतदिग्भादिर्भिन्नखाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सल दुःसहोग्र संसारचक्रकदनाद्रशतां प्रणीतः बद्ध स्वकर्मभिरुषत्तमतेऽङ्घ्रिमूलं प्रीतोपवर्गशरणं ह्यवसे कदा नु यस्मात् प्रिया प्रियवियोग सयोगजन्म शोकाग्निना सकलयो निषुदह्यमानः दुःखौषधं तदपि दुःखमत युद्धियायं भूमन् भ्रमामि वदते तव दास्ययोगं सोऽहं प्रियस्य सुहृदः परदेवताय लीला कथास्तव नृसिंह विरिञ्च गीताः अञ्जस्ति तर्म्यग्निगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालय हंससङ्गः बालस्य नेह शरणं पितरो नृसिंह नार्तस्य चागद मुदन्वति मुञ्जतो नः तप्तस्य तत्प्रतिविधीर्य इहाञ्जशेष्ट तावद्विभो तनुभृतां त्वदुपेक्षितानां यस्मिन्यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यदुत यत्वरः परो वा भावः करोति विकरोति पृथक् स्वभावः सञ्चोदितस्तदखिलं भवतः स्वरूपं मायामनः सृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यदजयार्पितषोडशारं संसारचक्रमजकोतितरेत त्वदन्यः सत्त्वं हि नित्यविजितात्मगुणः स्वधाम्ना कालो वशिक्षितविसृज्य विसर्गशक्तिः चक्रे विशिष्टमजयेश्वरषोडशारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नं दृष्टामयादिविभोऽखिलधीष्ण्यपानाम् आयुश्रिवो विभव इच्छति याञ्जनोऽयं येष्मत्पितुः कुपितः स विजृम्भितं भ्रू विस्फुर्जितेन लुलितः स तु ते निरस्तः तस्मादमुस्तनु धृता महमाशिशोग्य आयुश्रियं विभवमेन्द्रियमाविरिञ्चात् नेच्छामि ते विलुलितानुर्विक्रमेण कालात्मनोपनयमां निजभृत्यपार्श्वं कुत्राशिषा श्रुतिसुखा मृगतूष्णीरूपाः क्वेदं कलेवरमशेषरुजां विरोह निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलवे समयं दुरापेः क्वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्वतवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमाय यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिर्भवतो ननु स्याद् जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरो रिवते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन्तसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहं कथं नु विसृजे तव भृत्यसेवाम् मत्प्राणरक्षणमनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यमृतं विधातुं खङ्गं प्रगृह्य यदवोचद सद्विविद्ध सुस्वामीश्वरो मदपरो वतुकं हरामि एकस्त्वमेव जगदे ततमुष्यत्यत्त
त्वमाद्यन्तयो पृथगवश्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तेरवसित तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं ह्यपार्थ यद् यस्य जन्म निधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवदिष्टतर्वोः न्यस्येदतात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीह योगेन मीलितदृगान् मणिपीतनिद्रस्तुर्ये स्थितो न तु तमो न गुणाश्च युङ्क्षे तस्यैव तेव पुरिदं निजकालशक्त्या सञ्चोदितप्रकृतिधर्मण आत्मगूढम् अम्भश्यनन्तशयनाद्विरमत्समाधिर्नाभेरभूतस्वकणी कावटवन्महाब्जम् तत्सम्भवः कविरतोऽन्यदपश्यमानस्त्वां बीजमात्मनि ततं सबहर्विचिन्त्य नाविन्ददब्धशतमप्सु निमज्जमान जातेऽङ्कुरे कथमुहोपलभेत् बीजम् स त्वात्मयो निरतिविस्मित आस्थितोऽब्जं कालेन तीव्रततपसा परिशुद्धभावः त्वामात्मनीश भुवि गन्धमिवाति सूक्ष्मं भूतेन्द्रियाशयसमये विततं ददर्श एवं सहस्रवदनाङ्घ्रिशिरः करोरुणा साश्यकर्णनयनाभरणायुधाढ्यम् मायामयं सदुपलक्षितसन्निवेशं दृष्ट्वा महापुरुषमापमुदं विरिञ्च तस्मै भवान् हयशिरस्तनुवं च बिभ्रत् वेदद्रुहावतिबलो मधुकेटभाख्यो हत्वा नयच्छ्रुतिगणास्तु रजस्तमश्च सत्त्वं तव प्रियतमां तनुमामनन्ति इत्थं नृतिर्यगृषिते वजसावतारे लोकान् विभास्वयसि हंसि जगत्प्रतीपान् धर्मं महापुरुषपाशि युगानुवृत्तं छन्नकलो यदभवश्रीयुगोऽथ सत्त्वम् नेतन्मनस्तव कथासु विकुण्ठनाथ संप्रीयते दुरितदुष्टमसाधु तीव्रं कामातुरं हर्षशोकभयेषणार्थं तस्मिन् कथं तव गतिं विमशामि दीनः जिह्वै कतोच्युत विकर्षति मा वितृप्ता शिश्नोऽन्यस्तस्त्वगुदरं श्रवणं कुतश्चित् घ्राणोऽन्यतश्च फलदृक् क्व च कर्म शक्तिर्बह्वयः सपत्न इव गेहपतिं लुनन्ति एवं सकर्म पतितं भव वैतरण्या मन्योऽन्यजन्म मरणाशनभीतभीतम् पश्यन् जनं स्वपर विग्रह वैरमेत्रं हन्तेति पारचरपि प्रीहिमूढमद्य कोऽन्वत्र तेऽखिल गुरो भगवन् प्रयास उत्तारणेश्य भवसम्भवलोपहेतो मूढेषु वै महदनुग्रह आर्तबन्धो किं तेन ते प्रियजनाननुसेवतां नः नैव द्विजे परदुरत्यय वैतरण्यास्त्वद्वीर्यगायन महामृतमग्निचित्तः शोचै ततो विमुखचेतस इन्द्रियार्थम् आयासुखाय भरमुद्वहतो विमूढान् प्रायेण देवमुनया स्वविमुक्तिकामा मौनं चरन्ति विजनेन परार्थनिष्ठा नेतान् विहाय कृपणान् विमुक्ष एको नान्यं त्वदस्य शरणं रमतोऽनुपश्ये नन्मेथुनाद्गृहमेधिसुखं हि तुच्छं कण्डूयनेन करयोरिव दुःखदुःखं प्रीप्यन्ति नेह कृपणा बहु दुःखभाजः कण्डूति वन्मनसिजं विषहेत धीरः मौनव्रतश्रुततपोऽध्ययनस्वधर्म व्याख्यारहो जपसमाधय आपवर्ग्या प्रायः परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युत न वात्र तुदाम्बिकानां
रूपे इमे सदसति तव वेद सृष्टे बीजांकुरा विवन चान्यदरूपकस्य युक्ता समक्ष भूय भत्र विचिन्वते त्वाम् योगेन वह्निमिव दारुसुनान्यतः स्यात् त्वं वायुरग्निर्वनिर्वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयं चिदनुग्रहश्च सर्वं त्वमेव सगुण विगुणश्च भूमन् नान्यत्वदस्यपि मनोवचसा निरुक्तम् नैते गुणानुगुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हेत्वा मेवं विमृश्य सुधियो विरमन्ति शब्दात् तत्ते हतं मनमः स्तुति कर्म पूजा कर्म स्मृतश्चरणयो श्रवणं कथायां संसेवया त्वयि विनेति सडङ्गया किं भक्तिं जनः परमहंस गतो लभेत नारद उवाच एतावद्वर्णित गुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीत यतमन्युरभासत श्रीभगवानुवाच प्रह्लाद भद्र भद्रं ते प्रीतोऽहं ते सुरोत्तम वरं वृणीष्वाभिमतं कामपूरोऽस्म्यहं नृणाम् माम प्रीणत आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तुरात्मानं तप्तुमर्हते प्रीणन्ति ह्यथ मां धीरा सर्वभावेन साधवः श्रेयस्कामा महाभागा सर्वासामाशिषाम्पते एवं प्रलोभ्यमानोऽपि वरैर्लोकप्रलोभने एकान्त्वाद भगवते नेच्छत्ता न सुरोत्तमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे प्रह्लाद चरिते भगवत स्तवो नाम नवमोऽध्यायः अथ दशमोऽध्यायः नारद उवाच भक्तियोगस्य तत्सर्व अन्तरायतयार्थकः मन्यमानो ऋषिकेशं स्मयमान उवाच प्रह्लाद उवाच मां प्रलोभयोत्पत्त्या सक्तं कामेषु तेर्वरे तत्सङ्गभीतो निर्विण्णो मुमुक्षुत्वामुपाश्रितः भृत्यलक्षणजिज्ञासुर्भक्तं कामेष्वचोदयत् भवान् संसारबीजेषु हृदयग्रन्थिषु प्रभो नान्यथा तेऽखिल गुरो घटेत करुणात्मनः यस्त आशीष आशास्ते न स भृत्यः स वैवणे आशासानो न वैभृत्यः स्वामिन्याशीष आत्मनः न स्वामी भृत्यतः स्वाम्यम् इच्छन् यो राति चाशिषः अहं त्वकामस्त्वभक्तस्त्वं च स्वाम्यनपाश्रयः नान्यथेहावयोरर्थो राजसेवकयोरिव यदि राशीष मे कामान् वरास्त्वं वरदर्शभ कामान् हृदय संद्रोहं भवतस्तु वृणे परम् इन्द्रियाणि मनः प्राण आत्मा धर्मो धृतिर्मतिः धृः सृष्टेजः स्मृतिः सत्यं यस्य नश्यन्ति जन्मना विमुञ्चति यदा कामन् मानवो मनसि स्थितान् तर्ह्येव पुण्डरीकाक्ष भगवत्त्वाय कल्पते नमो भगवते तुभ्यं पुरुषाय महात्मने हरये भूतसिंहाय ब्रह्मणे परमात्मने नृसिंह उवाच नैकान्तिनो मे मयि जात्विहाशीष आशासते मुत्र च ये भवद्विधाः अथापि मन्वन्तरमेद तत्र दैत्येश्वरेणामनुभुङ्क्ष भोगान् कथा मदीयाजुषमाणः प्रियास्त्वम्
आवेश्य मामात्मनि संतमेकम् सर्वेषु भूतेषु धियज्ञमीशम् यज्वस्य योगेन च कर्म हिन्वन् भोगेन पुण्यं कुशलेन पापं कलेबरं कालजवेन हित्वा कीर्तिं विशुद्धां सुरलोकगीतां विताय मामेष शिमुक्तबन्धः य एतत्कीर्तयेन्मह्यं त्वया गीतमिदं नरः त्वां च मां च स्मरन् काले कर्मबन्धात् प्रमुच्यते प्रह्राद उवाच वरं वरय एतत्ते वरदेशान् महेश्वर यदनिन्दत पिता मे त्वां विद्वांस्तेज ऐश्वरं विद्धामर्षाशयः साक्षात् सर्वलोकगुरुं प्रभुं भारतिहेतिमिषा दृष्टिस्त्वद्भक्ते मयि चाघवान् तस्मात् पिता मे पूयेत दुरन्ताद्दुस्तरादघात् पूतस्ते पाङ्गसन्दृष्टस्तदा कृपणवत्सल श्रीभगवानुवाच त्रिशप्तिभिः पिता पूतः पितृभिः सह ते नघ यत्साधोऽस्य गृहे जातो भवान् वैकुलपावनः यत्र यत्र च मद्भक्तः प्रशान्ता समदर्शिनः साधवः समुदाचारास्ते पूयन्त्यपि कीकटाः सर्वात्मना नहिषन्ति भूतग्रामेषु किञ्चन उच्चावचेषु दैत्येन्द्र मद्भावेन गतस्त्रियः भवन्ति पुरुषालोके मद्भक्तस्त्वामनुव्रताः भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपधृक् कुरु त्वं प्रेतकार्याणि पितुपूतस्य सर्वशः मदं स्पर्शनेनाङ्गं लोकान्याश्यास्ति सुप्रजाः पित्यं च स्थानमातिष्ठ यथोक्तं ब्रह्मवादिभिः मय्या वैश्यमनस्तात कुरु कर्माणि मत्परः नारद उवाच प्रह्रादोऽपि तथा चक्रे पितुर्यत्साम्परायिकम् यथाह भगवान् राजन् भिषिक्तो द्विजोत्तमः प्रसादसुमुखं दृष्ट्वा ब्रह्मा नरहरिं हरिं स्तुत्वा वाग्भिः पवित्राभिप्राह देवादिभिर्वतः ब्रह्मोवाच देवदेवाखिलाध्यक्ष भूतभावन पूर्वज दिष्टयाते निहतः पापो लोकसन्तापनोऽसुरः योऽसौ लब्धवरो मत्तो न बध्यो मम सृष्टिभिः तपो योगबलो दद्ध समस्तनिगमानहन् दिष्ट्याश्च तनयः साधुर्महाभागवतोर्भकः त्वया विमोचितो मृत्योर्दिष्ट्या त्वां समितोऽधुना एतद्वपुस्ते भगवन् ध्यायतः प्रयतात्मनः सर्वतो गोप्तसन्त्रायसान् मृत्योरपि जिघांसतः नृसिंह उवाच मैवं वरोऽसुराणां ते प्रदेयः पद्मसम्भवः वरः क्रूरनिसर्गाणां हीनानामृतं यथा नारद उवाच इत्युक्ता भगवान्नान्न जंस्तत्रैवान्तर्तधे हरिः अदृश्यः सर्वभूतानां पूजितः परमेष्ठिना ततः सम्पूज्य शिरसा ववन्दे परमेष्ठिनं भवं प्रजापतिं देवान् प्रह्रादो भगवत्कलाः ततः काव्यादिभिः सार्धं मुनिभिः कमलासनः दैत्यानां दानवानां च प्रह्रादमकरोत्पतिं प्रतिवन्द्य ततो देवा प्रयुज्य परमाशिषः स्वधामानीययूराजन् ब्रह्माद्य प्रतिपूजिताः एवं तो पार्षदो विष्णोः पुत्रत्वं प्रापितोदितेः हृदि स्थितेन हरिणा वैरभावेन तौ हतौ पुनश्च विप्रशापेन रक्षसौ तौ बभूवतुः कुम्भकर्णदशग्रीवो हतौ तो रामविक्रमे शयानो युधि निर्भिन्न हृदयो रामसायके तच्चितो जहतुर्देहं यथा प्राक्तन जन्मनि ताविहात पुनर्जातो शिशुपालकरुषजो
हरो वैरानुबन्धेन पश्यस्तस्ते समीयतुः एनः पूर्वकृतं यत्तद् राजानः कृष्णवैरिणः जहुस्त्वन्ते तदात्मानः कीटः पेशस्कृतो यथा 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 भगवतो भक्त्या परमयाभिधा नृपाश्चेद्यादयः सात्म्यं हरेस्तच्चिन्तया ययुः।